आदौ अहं पतञ्जलि मुनिः यः योगशास्त्रस्य प्रवर्तकः तस्मै अहं वन्दनानि निवेदयामि। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां प्राञ्जलिं प्राञ्जलिरानतोऽस्मि। वयं सर्वे एकः प्रसिद्धः प्राचीनः श्लोकः अस्ति संस्कृतभाषायां। द्वाविमौ पुरुषौ लोके सूर्यमण्डलभेदिनौ परिव्राट् योगयुक्तश्च रणे चाभिमुखो हतः इति पराशरस्मृतिः। अत्र सर्वेपि संस्कृतम् अवगन्तुं शक्नुवन्ति किल? हरि ओम्। सर्वे संस्कृतम् अवगच्छन्ति। सर्वे अवगच्छन्ति, समीचीनम्। अस्मिन् श्लोके किम् उक्तमस्ति इति चेत् द्वौ जनौ द्विविध जनाः तत्र सूर्यमण्डलमपि भित्त्वा परमात्मनः पदं प्राप्नुवन्ति इति। के ते जना कौ तौ द्विविधौ जनौ इति चेत् एकः योगे रतः योगी योगाद्यभ्यासे रतः योगी सः सूर्यमण्डलं भित्त्वा परमपदं प्राप्नोति। अन्यः कः इति चेत् रणे च अभिमुखो हतः यः वीरः सैनिकः देशार्थं युद्धं कुर्वन् रणे वीरमरणं प्राप्नोति, स्वजीवनस्य त्यागं करोति, सः अपि योगी यत् स्थानं प्राप्नोति तदेव स्थानं प्राप्नोति इति। सद्यः काले भारतदेशे चीन वैरिभिः सह युद्धं कृत्वा तत्र अस्माकं बहवः वीराः वीरगतिं प्राप्तवन्तः। सा एव गतिः नाम योगिनामपि या प्रशान्तस्थितिः अन्ते लभ्यते सा एव गतिः वीराणामपि भवति। अतः तान् वीरान् नत्वा ते अपि एकया दृष्ट्या योगिनः एव तान् अत्र संस्मृत्य तेषां नमस्कारं कृत्वा एतं विचारम् मम विचारं यथामति अहम् अत्र प्रस्तोतुम् इच्छामि। वयम् इदानीं विश्वयोगदिनस्य आचरणं कुर्वन्तः स्मः। तत्र विशिष्य 2014 तमे वर्षे यूनैटेड नेशन्स इति संस्था अस्ति। तत्र रेजोल्यूशन तत्र पास कृतम् आसीत् 11th डिसेम्बर् 2014 मध्ये यूएन मध्ये तस्य एतत् पास कृतम् आसीत्। अस्माकं सर्वेषाम् अभिमानस्य विषयः 70,100 राष्ट्राणि एतत् प्रपोजल रेजोल्यूशन कृते समर्थनं दत्तवन्ति। almost unopposed passing of the proposal for World Yoga Day celebration. तत् यत् चित्रं भवन्तः पश्यन्ति तेषाम् ऑफिशियल वेबसाइट तः एव तत् रेजोल्यूशन चित्रम् अस्ति। तत्र ते वदन्ति किमर्थं विश्वयोगदिनम् इति वयम् आचरणं कुर्मः इति यूएन मध्ये एव तेषां सूचना अस्ति। एकं देशे नाम NCD इति वदन्ति। NCD इति चेत् नॉन कम्युनिकेबल डिसीजेस इति। वयम् इदानीं कोरोना इति पश्यामः किल, तत् कम्युनिकेबल डिसीज एकस्य अनन्तरम् एकं प्रति तत् संक्रामति। असांक्रामिक रोगाः भवन्ति, डायबिटीज, ब्लड प्रेशर, तद् अनन्तरं हार्ट प्रॉब्लम, ओबेसिटी इत्येतादृश समस्याः भवन्ति। अनन्तरं मस्क्युलोस्केलेटल प्रॉब्लम भवति, नाम तत्र किं पृष्ठवेदना बैक पेन इति भवति, रूमेटिक आर्थराइटिस इत्यादि वदन्ति। तो तादृश रोगाः NCD इति उच्यते। तेषां सर्वेषामपि रोगाणां निवारणार्थम् अत्यन्तं योगः प्रशस्तः उपायः इति उच्यते। तस्मात् योगः सर्वैः अभ्यसनीयः। अतः विश्वयोगदिनं तद्विषये जागरणं सर्वत्र प्रसृतं भवेत्। अतः विश्वयोगदिनम् आचरणीयम् इति तत्र कारणम् उक्तमस्ति। पुनः हेल्दी लाइफस्टाइल प्रैक्टिस इत्यपि उक्तमस्ति योगस्य विषये।
तन्नाम जीवने स्वस्थताम् अनुभवितुं नाम मनश्शान्तिम् अनुभवितुं उत्तम जीवनशैली योगः इति। योगः नाम केवलं नासिकाग्रहणम् अथवा हस्तस्य उपरि तदपि अस्ति, नेत्रे निमील्य उपवेशनं तत्सर्वमपि अस्ति, परन्तु तेन समम् आहारः विहारः व्यवहारः एते सर्वेपि अंशाः सन्ति। कः आहारः स्वीकरणीयः, कथं स्वीकरणीयः इत्यादि अपि अस्ति। अनन्तरं विहारः, कीदृश एक्सर्सैस् करणीयं, कुत्र सञ्चारः करणीयः, कथं सञ्चारः करणीयः इत्यादि अस्ति। अनन्तरं व्यवहारः, वयं वाचा मनसा शरीरेण नानाविधानि कार्याणि कुर्मः, तेषां विषयेपि नियमनं। सो एतदेव लैफ् स्टैल् इति उच्यते। अतः तेषां विषये नियमनमपि योगशास्त्रे लभ्यते। अतः तत्सर्वं वयं पालयामः चेत् जीवनं स्वस्थं शान्तं भवति। तेन समाजः, देशः, विश्वं सर्वमपि शान्तं भवति। अतः विश्वयोगदिनम् आचरणीयम् इति तत्र उक्तमस्ति। अनन्तरं होलिस्टिक् अप्रोच् टु हेल्त् भवति योगद्वारा। होलिस्टिक् अप्रोच् टु हेल्त् इत्युक्ते किम् इति चेत्, इदानीं आलोपति मध्ये किं वदन्ति, शिरोवेदना अस्ति वा, तर्हि शिरोवेदनार्थम् एकां गुलिकां खादतु, तर्हि शिरोवेदनायाः दमनं भवति, शमनं न अपि तु दमनं भवति, सप्रेस् भवति। शिरोवेदना सप्रेस् भवति, तद् उदरवेदना रूपेण अनन्तरम् आगच्छति। अतः सामान्यतः अलोपति मध्ये यदा यदा वयं सामान्यतः पश्यामः, नाम अलोपति मध्येपि उत्तमचिकित्साक्रमाः सन्ति, परन्तु सामान्यतः अप्रोच् कथमस्ति, अलोपति मध्ये रोगदमनस्य उपायः अस्ति, परन्तु योगशास्त्रे आयुर्वेदे योगशमनस्य उपायः भवति। किं मूलकारणं, शिरोवेदना किमर्थम् आगता इति चिन्तनीयम्, अथवा उदरवेदना किमर्थम् आगता इति मूलतः अन्ततः गत्वा, ओ अत्र टेन्शन् अस्ति, यदि रिलैक्स् करोति तर्हि स्वयं शिरोवेदना शाम्यति। साक्षात् पैरासिटामोल् वा क्रोसिन् वा स्थापयित्वा शिरोवेदनायाः दमनं न करणीयम्। यदि तत्र योगनिद्रा इत्यादि अभ्यासद्वारा शरीरं रिलैक्स् कुर्मः, तदा स्वयमेव तत्र तस्य परिहारः भवति इति समग्रदृष्टिः। इत्येवं यदि शिरसि वेदना तर्हि मनसः शमनम् इत्येवम्। अतः शिरः मनः शरीरं सर्वमपि परस्पर सम्बद्धमस्ति। अतः समग्रदृष्टिः चिकित्सायां योगस्य अस्ति, लॉपसाइडेड थिंकिंग न भवति इति यूएन डॉक्युमेंट मध्ये एव अस्ति। तस्मात् कारणात् वयं विश्वे योगस्य जागृतिः भवेत् इति योगदिनस्य आचरणं वयं कुर्मः इति तद् यूएन डॉक्युमेंट मध्ये उक्तमस्ति। अधुना कोरोना दृष्ट्यापि वयं यदा पश्यामः, कम्युनिकेबल डिसीज दृष्ट्या अपि योगस्य अत्यन्त महत्वपूर्ण स्थानमस्ति। इदानीं सांक्रामिक रोगः अस्ति कोरोना डिसीज, तस्य यदि अन्यस्य सकाशात् मां प्रति आगच्छति सः रोगाणुः, मम शरीरे सः प्रतिष्ठां न लभेत। तदर्थं किं भवेत्, मम शरीरे रोगनिरोधक शक्तिः समीचीना भवेत्। यदि अहं प्रतिदिनम् आसनं प्राणायामं ध्यानं मम आरोग्यानुसारं यदि अहं करोमि, मम शरीरे रोगनिरोधक शक्तिः वर्धिता भवति। कोरोना वा भवतु अन्यत् किमपि वा भवतु, यदि आगच्छति तर्हि मम शरीरे तत् स्थानं न प्राप्नोति। अतः रोगनिरोधक शक्तिवर्धनमपि योगद्वारा भवति इति अद्य प्रधानमन्त्री अपि स्वस्य भाषणे उक्तवान् अस्ति। तस्मात् नानाविधदृष्ट्या वयं तत्र योगस्य महत्त्वम् अस्ति। अतः विश्वयोगदिनस्य अस्माकम् आरोग्यं खलु, तत्र धर्मार्थ काम मोक्षाणाम् आरोग्यं मूलकारणम् इति आयुर्वेदे वयं पश्यामः। धर्मः वा भवतु, अर्थः वा भवतु, कामः वा भवतु, मोक्षः वा भवतु, सर्वविध पुरुषार्थानां प्राप्त्यर्थं मुख्यं किम्, आरोग्यं मुख्यम्। अतः आरोग्यं यदि सम्यक् अस्ति, अन्यत् सर्वमपि वयं सम्यक् कर्तुं शक्नुमः। शरीरमाद्यं खलु धर्मसाधनम् इति तत्र कुमारसम्भवे अपि दृश्यते। अतः शारीरिक मानसिक आरोग्यादिकं यदि वयं योगेन सम्पादयामः, अन्यत् जीवने अस्माकं यद्यद् लक्ष्यं, सामाजिकं सत्कार्यं, संस्कृतकार्यं, समाजकार्यं, देशकार्यं सर्वमपि वयं सम्यक् कर्तुं शक्नुमः। तत् योगस्य महत्त्वम् अस्ति। एवम् अस्ति। योगः इति वयं सामान्यतः वयं जानीमः, श्रुतवन्तः एव।
इदानीमपि अहमपि उक्तवान् योगः नाम यम नियम आसन योगः नाम आसनं नाम एक्सरसैज रूपेण क्रियते अनन्तरं प्राणायामादिकं क्रियते तत्र श्वासोच्छ्वासादिकम् अनन्तरं ध्यानम् इति नेत्रे निमील्य जनाः कुर्वन्ति परन्तु योगस्य केचन अभ्यासाः एते परन्तु मूलतः वयं यदि गच्छामः पश्यामः योगस्य कः अर्थः भवति इति चेत् युजिर् योगे नाम अलाइनमेंट इति उच्यते नाम संयोगः एकस्यां पंक्तौ तत्र अलाइन करणीयं नाम वयं क्रीडासु वा अथवा अस्माकं फिजिकल ड्रिल्स मध्ये वयं पश्यामः किल एकस्यां पंक्तौ जनाः तिष्ठन्ति चेत् कथं सुन्दरं भवति तद् दृश्यं पंक्तौ स्थित्वा नानाविध अभ्यासादिकं कुर्वन्ति अलाइनमेंट अस्ति चेत् सर्वत्र सौन्दर्यं भवति सर्वत्र स्वास्थ्यं भवति सर्वत्र सुखं भवति अतः योगः अपि अलाइनमेंट जॉइनिंग सिस्टमैटिक अरेंजमेंट एव योगः सामान्यतः योगस्य बहवः अन्ये अर्थाः सन्ति आध्यात्मिक दृष्ट्या वयं युवानः अस्माकं दृष्ट्या वयं पश्यामः चेत् योगस्य सामान्यतः अलाइनमेंट इति अर्थं वक्तुं शक्नुमः अलाइनिंग व्हाट कस्य कस्य तत्र पंक्तिशः अथवा व्यवस्थित क्रमेण संयोजनम् इति चेत् अस्माकं मनसः अस्माकं प्राणस्य शरीरस्य च अलाइनमेंट अस्माकं मनः अन्यत्र शरीरम् अन्यत्र प्राणः अन्यत्र इत्यादि गच्छति चेत् किं भवति जीवने अस्तव्यस्तता भवति अस्माकं शरीरस्य उपकरणानि एतानि उपकरणानि सर्वाण्यपि एकस्यां दिशि गच्छन्ति चेत् किं भवति सशक्ततया वयं ऊर्जा सहितते इदानीम् अश्वः रथं नयति इति चिन्तयन्तु एकः अश्वः अस्यां दिशि गच्छति अन्यः अश्वः साक्षात् गच्छति तृतीयः अश्वः अस्यां दिशि गच्छति इति चेत् अग्रे गन्तुं शक्यते वा न तर्हि तद् सः रथः भग्नः भवति अथवा दिशाहीनः भवति एवमेव अस्माकं मनः प्राणः शरीरम् इत्येवं यदा तत् मिस्अलैन्ड भवति तदा प्रगतिः साधयितुं न शक्यते यदा एतेषां सर्वेषाम् अलाइनमेंट वयं साधयितुं शक्नुमः एव युजिर् योगे तदा सवेगं यथा अश्वाः सर्वेपि समान दिशि यदि धावन्ति तर्हि शीघ्रं सः सारथिः लक्ष्यं प्राप्नोति किल एवमेव अलाइनमेंट ऑफ ब्रेथ बॉडी एंड द माइंड टुगेदर तत् वयं योगः इति अस्माकं दृष्ट्या वयं चिन्तयितुं शक्नुमः तदर्थं बहवः उपायाः विशिष्य अष्टांग योगः इति उच्यते यमः नियमः आसनं प्राणायामः प्रत्याहारः धारणा ध्यानं समाधिः इत्येवम् अष्ट अंगानि भवन्ति अत्र मनसः प्राणस्य अनन्तरं शरीरस्यापि तत्र सन्तुलनं संयोजनं उत्तमक्रमेण एकदिशीकरणं तत्सर्वमपि एतद्द्वारा सिद्ध्यति अतः अन्यत् वयं विशिष्य पश्यामः योगे अहं यथा उक्तवान् आसनं प्राणायामः ध्यानम् इत्यादि विषयाः सन्ति तेन सह यदा यम नियम विषये पश्यामः अहिंसा सत्यम् अस्तेयम् अस्तेयं नाम चौर्यं न कर्तव्यम् अस्तेयं ब्रह्मचर्यं नाम इन्द्रिय निग्रहः इति भवति अपरिग्रहः नाम यावत् आवश्यकं जीवने तावदेव स्वीकरणीयम् अपेक्षा अतिरिच्य वस्तूनां संग्रहं यदा यदा वयं कुर्मः सः योगः न भवति अतः अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रह एतत् सर्वमपि योगः एव अनन्तरं शौचं नाम स्वच्छ भारत इति प्रधानमन्त्री वदति किल अतः विश्व योग दिनमेव योगः इति न स्वच्छ भारत अभियानमस्ति सः अपि योगः एव यतोहि शौचमपि योगः एव सन्तोषः नाम कंटेन्टमेंट यदस्ति तेन मनसि सन्तोष प्राप्तिः अनन्तरं तपः स्वाध्यायः ईश्वर प्रणिधानं भगवती श्रद्धा एतत् सर्वमपि योगः एव आसन प्राणायाम ध्यानैः सह एतेषामपि पालनमपि योगः एव भवति इति योगस्य विषये किञ्चित् दृष्टि वैशाल्य प्राप्त्यर्थम् अहम् एतत् कथयामि एतत् सर्वम् अन्तर्भाव्य एव योगः भवति परन्तु स्टार्टिंग पॉइंट कुत्र सामान्यतः आसनं प्राणायामः इति स्टार्टिंग पॉइंट यदा योग क्षेत्रे वयम् अग्रे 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 वयं प्रविशामः तदा तत्र
बहु उत्तमं तत् क्षेत्रमस्ति। अनन्तरम् अस्माकम् आत्मपरिष्कारार्थं तत्र बहवः तत्र विषयाः सन्ति। एतत् योगस्य वैशाल्यं, योगस्य वैशिष्ट्यं, तस्य परिचयम् अहम् एतद्द्वारा कर्तुम् इष्टवान्। अनन्तरम् इदानीं सामान्यतः युवकानां समीपे यदि कमपि विषयं, वयं सर्वे युवानः, यूनां समीपे एकः विषयः चर्चयितव्यः चेत् जनाः पृच्छन्ति, परन्तु सामान्यदृष्टिः तथा अर्थं कैरियर दृष्ट्या अपि योगस्य किमपि स्थानमस्ति वा, योगाभ्यासेन अथवा योगस्य तत्र अनुष्ठानेन तादृश उपयोगः अस्ति वा इति चेत् कैरियर दृष्ट्या अपि योगस्य अत्यन्तं महत्त्वपूर्ण स्थानमस्ति। सो इट इज आल्सो वन ऑफ द ल्यूक्रेटिव कैरियर्स इति वयं वक्तुं शक्नुमः। प्रायः 5-6 वर्षेभ्यः पूर्वमेव आयुष प्रैक्टिसेस, नाम आयुर्वेद योग यूनानी सिद्ध होमियोपैथी प्रैक्टिसेस, तेषाम् एन्युअल टर्नओवर 12,000 crores इति उच्यते। अतः तद् विशाल इंडस्ट्री। यथा तत्र इन्फॉर्मेशन टेक्नोलॉजी इत्येतत् वेरी बिग इंडस्ट्री इति उच्यते, एवं योग इंडस्ट्री अपि। सो एतत् डेटा किञ्चित् पुरातनमस्ति, इदानीम् इतोपि किञ्चित् वर्धितं भवति, अतः तादृशमस्ति। पुनः प्रायः वर्षचतुष्टयात् पूर्वं वयं पश्यामः $27 बिलियन इति चेत् 1,72,700 crores। सो तावदस्ति अमेरिका मध्ये योगस्य टर्नओवर, नाम योगस्य विषये केवलम्। अनन्तरं 24 मिलियन अमेरिकन्स् इति उच्यते। पुनः ते योगस्य अभ्यासं कुर्वन्ति। यतोहि अस्माकं सामान्यतः कैरियर दृष्ट्या, जीवन दृष्ट्या सर्वदापि वयं तत्र पाश्चात्यानेव पश्यामः किल, अतः तैः अपि एषः विषयः स्वीकृतः इति द्योतनार्थम्। अमेरिका देशे क्रियते चेत् विशिष्टं श्रेष्ठम् इति न अर्थः, तथापि तत्रापि एतस्य अत्यन्तम् उपादेयता अस्ति। पुनः 2008 तः 14 पर्यन्तं पश्यामः, योग संबद्ध व्ययं कर्तुं जनाः बहु उत्सुकाः इति, नाम योग कक्ष्याः, अनन्तरं योग कान्फरेन्सेस्, योग पुस्तक प्रकाशनम् इत्यादि बहु अस्ति। तादृश कार्येषु 88% इंक्रीज इन योगा एक्सपेंडिचर इति वयं तत्र द्रष्टुं शक्नुमः। अनन्तरं सामान्यतः योगा इंस्ट्रक्टर यः अस्ति, योगं यः पाठयति, योग शिक्षकः यः अस्ति, तस्य वेतनमपि महत्। पर इयर $20,000 तः $1,53,000 पर्यन्तं सः योग शिक्षकः प्राप्तुं शक्नोति। अनन्तरं CNN वेबसाइट मध्ये टॉप 100 कैरियर ऑप्शन्स मध्ये योगः अस्ति। सामान्यतः वयं 10th 12th इत्यादि समाप्य यदा चिन्तयामः किं करणीयम् इति चेत् IT करणीयम् अथवा तत्र इंजीनियरिंग किमपि स्वीकरणीयम् इत्यादि चिन्तनं भवति, परन्तु विश्वे योगः इज अगेन टॉप कैरियर ऑप्शन इति वयं न वदामः, CNN मध्ये एव तत् सूचितमस्ति। अतः यथा इंडस्ट्रियलिस्ट इति पदमस्ति, एंटरप्रेन्योर इति आंग्लभाषायां पदमस्ति, अतः योगाधारेण यः स्वजीविकां कर्तुम् इच्छति, योगाधारेण स्वस्य जीवनं यः चालयितुम् इच्छति, योगा प्रोफेशनल इति उच्यते किल, एंटरप्रेन्योर इति वद योगाप्रेन्योर इति एकं पदमेव आंग्लभाषायां निर्मितमस्ति। कथं हाउ टू बिकम अ सक्सेसफुल योगा प्रोफेशनल इत्यादि विषये पुस्तकानि अपि आगतानि सन्ति। अतः यथा इंजीनियरिंग, यथा मेडिकल, अन्य एरोनॉटिकल इत्यादि इत्यादि वदन्ति, तत् समानमेव योगशास्त्रमपि। तत्रापि अत्यन्तम् उत्तम कैरियर ऑप्शन्स अस्ति। परन्तु वैशिष्ट्यं योगशास्त्रे किम् इति चेत् संस्कृतभाषायां वदन्ति शास्त्राय च सुखाय च इति, नाम जीवने सुखेन जीवितुं शक्नुमः, पुनः शास्त्रमार्गस्यापि अनुसरणं कृत्वा मनसः शान्तिं प्राप्तुं शक्नुमः, जीवने अग्रे उत्तम स्थितिं प्राप्तुं शक्नुमः, मनसः समाधानेन सद्विषयान् अपि अवगन्तुं शक्नुमः। अतः शास्त्रमपि सुखमपि योगशास्त्रद्वारा सिद्ध्यति इति परिचयार्थम्। तर्हि अहं तत्र अग्रे मम जीवनस्य विषये चिन्तयितुम् इच्छामि, परन्तु मम योगस्य व्हाट आर द डायमेंशन्स, कानि कानि मुखानि सन्ति योगस्य विषये मया एक्सप्लोर कर्तुम् इति चेत् योगस्य नानाविध मुखानि सन्ति। अतः योगः इति चेत् योगा टीचर एव भवेत् इति नास्ति। योगा फील्ड मध्ये अपि नानाविध
अवसराः सन्ति योगशास्त्रम् आधारीकृत्य नानाविध अवसराः सन्ति अत्र केनापि हस्तः उन्नीतः अस्ति प्रश्नकरणार्थम् अहम् एकं चिन्तितवान् मम विचारं प्रस्तौमि इदानीं मम मनसि विद्यमानान् विचारान् अहम् इदानीं कथयामि अन्ते प्रायः 10 निमेषाणां कालः यः भवति तत्र वयम् अहं प्रश्नान् स्वीकरोमि प्रश्नस्य उत्तराणि अहं यथामति दातुम् अन्ते प्रयत्नं करोमि तावता मध्ये यदि केऽपि प्रश्नाः भवन्ति तर्हि लिखित्वा स्थापयन्तु अन्तिम 10-15 निमेषाणां कालं तदर्थं वयं विनियुञ्ज्महे एतद् युक्तं किल अन्ते प्रश्नोत्तरम् अस्तु तत्र योगस्य 5 डायमेन्शन्स् नाम युवकानाम् अग्रे योगशास्त्रे प्रवृत्त्यर्थं 5 डायमेन्शन्स् इति वयं चिन्तयितुं शक्नुमः 5 S इति वक्तुं शक्नुमः संस्कृतिः स्वास्थ्यं समाजः शिक्षा शोधः इति 5 डायरेक्शन्स् इन् योगा अस्माभिः चिन्तयितुं शक्यते अस्माकं संस्कृति विषये ये आसक्ताः नाम अहं नृत्यं संगीतम् इत्यादि कलासु अहम् आसक्तः इति चेत् तस्यापि इदं योगक्षेत्रम् अत्यन्तम् उपयोगाय भवति अहं स्वास्थ्यदृष्ट्या आसक्तः आरोग्य हेल्त् प्रोफेशनल् अहं भवितुम् इच्छामि इति चेत् तस्यापि अवसरः योगा मध्ये भवति न मम उद्देश्यं समाजसेवा समाजोपयोगी किञ्चित् कार्यं करणीयम् इति चेत् समाजार्थमपि अहं कार्यं कर्तुं शक्नोमि योगम् उपयुज्य अनन्तरं मम आसक्तिः पठनपाठनं तत्र योगस्य पठनं योगस्य पाठनं पठनपाठने मम मतिः अस्ति अतः योगमपि तत्र पठनपाठनप्रवृत्तियुक्तानामपि तत्र योगे एजुकेशनल् आपर्चुनिटीस् टीचिंग प्रोफेशन मध्ये अपि योगे अवकाशाः सन्ति अनन्तरं रिसर्च माइंडेड अस्ति अहं नूतनं चिन्तयितुं शक्नोमि आविष्कर्तुं शक्नोमि इत्यादि चिन्तनम् इनोवेटिव क्रिएटिव रिसर्च ओरिएंटेड मम माइंड अस्ति अस्माकं एप्टिट्यूड सो कल्चरल एप्टिट्यूड अस्ति हेल्थ प्रोफेशनल एप्टिट्यूड अस्ति सेवा एप्टिट्यूड अस्ति एजुकेशनल एप्टिट्यूड अस्ति रिसर्च एप्टिट्यूड अस्ति इति चेत् सर्वेषु अपि सर्वविध एवं 5 विध अवसराः भवन्ति यूनां कृते कथमिति किञ्चित् विश्लेषणं कुर्मः वेगेन तत्र वयं यदा पश्यामः अस्माकं संस्कृतिः संस्कृतं संस्कृतेः ज्ञानार्थम् इति वयं वदामः एवमेव योगे एव अस्माकं संस्कृतिः निष्ठिता अस्ति यतोहि योगः सद्यः काले निर्मितः अथवा विषयः अथवा आविष्कृतं शास्त्रम् इति न अत्यन्तं प्राचीनं तत् शास्त्रं भवति ऋग्वेदादारभ्य युञ्जते मन उत युञ्जते धियः इति ऋग्वेद मन्त्राः सन्ति अनन्तरं तां योगमिति मन्यन्ते स्थिराम् इन्द्रियधारणाम् इति उपनिषत्सु अपि प्राचीन उपनिषत्सु कठोपनिषदि तस्य विषये निर्वचनं योगस्य डेफिनेशन् विषये अस्ति अतः अस्माकं संस्कृतज्ञानाम् अभिमानस्य विषयः यत् संस्कृतस्य आरम्भकालतः अपि तन्नाम ऋग्वेदकालात् आरभ्य अस्माकं ग्रन्थेषु रामायणं वा भवतु महाभारतं वा भवतु पुराणानि भवन्तु आगमशास्त्रं वा भवतु सर्वेषु ग्रन्थेषु योगस्य उल्लेखः वर्तते अतः संस्कृतज्ञः इतिहासप्रियः सर्वेपि तत्र योगस्य ज्ञानेन योगस्य उपयोगेन स्वशास्त्रे अधिकं ज्ञातुं शक्नुवन्ति भगवद्गीता पतञ्जलि योगसूत्राणि इत्येवम् अस्ति अनन्तरं सर्वाणि दर्शनानि मेनी सिस्टम्स ऑफ फिलॉसफी इति उच्यते वेदान्तः वा भवतु सांख्यं वा भवतु अन्य मीमांसा शास्त्रं वा भवतु सर्वाणि शास्त्राणि यानि सन्ति तैः सह अपि योगस्य सम्बन्धः भवति इदानीं कर्मानुष्ठानं करणीयं पूजा इत्यादि करणीया चेत् तत्र किं वदन्ति आचम्य प्राणानायम्य इति वदन्ति सर्वत्र प्राणायामः अस्ति अस्माकं पूजा पद्धतौ सर्वत्रापि प्राणायामः अस्ति कर्मानुष्ठान संदर्भे सर्वत्रापि प्राणायाम आसनादिकम् अस्ति अनन्तरं सांख्यशास्त्रं वा भवतु पुनः वेदान्तशास्त्रे बहुत्र योगस्य उपयोगः अस्ति अतः फिलासफी हिस्ट्री संस्कृतम् इत्यादि विषयेषु ये आसक्तिमन्तः तेषां सर्वेषामपि
अत्यन्तं विषयदायकः अत्यन्तं वेरी रिच् फील्ड् अस्ति तत्र योगः योगद्वारा स्वस्व आसक्तिं ते वर्धयितुं शक्नुवन्ति अतः येषां कल्चरल् एप्टिट्यूड् अस्ति तेषां कृते योगे अत्यन्तम् अधिकाः अवसराः सन्ति पुनः नृत्यं वा भवतु संगीतं वा भवतु आर्किटेक्चर अनन्तरं पाककला यथा इदानीं सात्विक आहारः इत्यस्य एषा प्रसिद्धिः जायमाना अस्ति अतः योग इदानीं यथा योगस्य प्रवृत्तिः प्रसारः अधिकः जातः तर्हि योगानुकूलं कीदृशः आहारः सेवनीयः इति तच्छास्त्रमपि इदानीं वर्धमानम् अस्ति योगा डायट योगा फूड इति अतः ये एतादृश किं वदन्ति भोजनशास्त्रेषु ये भोजनशास्त्रेपि येषाम् अभिरुचिः तत्रापि योगस्य स्थानम् अस्ति अतः अस्माकं कल्चर इति यद् विषयं वदामः फिलासफी रिलिजियन् आर्किटेक्चर डांस म्यूजिक अनन्तरं पाकशास्त्रम् इत्येतत्र अत्र सर्वत्र अपि योगस्य सम्बन्धः अस्ति एतानि क्षेत्राणि चित्वा तत्र कथं योगस्य सम्बन्धः अस्ति इत्येवं कश्चित् एक्स्प्लोर् कर्तुम् अर्हति एतेषु विषयेषु इतर संस्कृतयः कथम् एतस्य स्वीकरणं कुर्वन्ति इत्यादि विषये चर्चा अपि भवितुम् अर्हति एतेन ट्रावल कोरोना काले ट्रावल विषये वयम् अधिकं वक्तुं न शक्नुमः इतर संस्कृतिभिः सह अपि अत्यन्तं व्यवहारस्य इंडियन काउंसिल फॉर कल्चरल रिलेशनशिप इति वदन्ति अतः योगशास्त्रे प्रावीण्यं प्राप्य एतेषु कस्मिंश्चित् विषये यदि नैपुण्यम् अस्ति तर्हि इंडियन काउंसिल फॉर कल्चरल रिलेशनशिप द्वारा नाना देशेषु मम भारत सर्वकारस्य एव सा संस्था अस्ति नाना देशेषु भारतीय संस्कृति प्रचारक रूपेण अपि तत्र नाना देशेषु कार्यं कर्तुम् अवसरः भवति तत्र योगस्य एकं महत् स्थानम् अस्ति सो येषां कल्चरल एप्टिट्यूड अस्ति तेषां योगद्वारा अत्यन्तम् उत्तम अवसराः भवन्ति एतत् फर्स्ट डायमेन्शन अनन्तरं सेकेंड डायमेन्शन मम हेल्थ प्रोफेशनल अथवा आरोग्य दृष्ट्या मम इच्छा अस्ति तद्विषये अहं प्रोफेशनल भवितुम् इच्छामि इति यदि कस्य अभिरुचिः भवति तस्यापि योगक्षेत्रे अत्यन्तं अवकाशाः अधिकाः सन्ति यथा मया पूर्वम् उक्तं भारतदेशे वेलनेस इंडस्ट्री इत्यस्ति वेलनेस इति चेत् स्वास्थ्यरक्षणं नाम आरोग्यं नाम रोगनिवारणम् एकं स्वास्थ्यस्य परिरक्षणं हाउ कैन आई स्टे हेल्दी इत्यादि विषये तत् बिजनेस अस्ति भारतदेशे सर्वत्र नाम योगा द पायलट्स इत्यादि अभ्यासाः सन्ति तेषाम् इंडस्ट्री वर्थ 49,000 crores इति भवति तस्मात् अत्यन्तं विपुलं तत् क्षेत्रम् अस्ति अन्यत् योगस्य वैशिष्ट्यं यथा मया उक्तं पूर्वं नॉन इन्वेसिव भवति नाम शरीरस्य रोगनिवृत्तिः शरीर उपकरणैः एव so nothing from outside is introduced into the body यथा वयम् औषधादिकं गिलामः तेन आरोग्य प्राप्तिः परन्तु तेनैव औषधेन किमपि किं नेगेटिव साइड इफेक्ट्स भवति किल योगे तादृशं न भवति सम्यक् उत्तम शिक्षकस्य समीपे वयं तद् अभ्यासं कुर्मः चेत् किं भवति सो शरीरस्य स्वास्थ्यं शरीरेण एव शरीर अङ्गेन एव सिद्ध्यति कृष्णमाचार्यः इति प्रसिद्धः योगी सः वदति शरीर व्याधिहानाय शरीरम् उपयोजयेत् शरीरे व्याधिः अस्ति चेत् शरीरेण एव तद् निवारणीयं बाह्य उपकरणैः न अतः तदर्थम् एतद् उपयोगी अस्ति अतः जनानाम् एतद्विषये महती अभिरुचिः अस्ति यतोहि शरीरेणैव शरीरस्य रोगनिवृत्तिः भवति इति कारणेन जनानाम् अत्र इन्वेसिव न भवति इन्वेसिव नाम something foreign is introduced into the body इति न भवति तस्मात् सर्वेपि इदानीम् ऑर्गेनिक इति वदन्ति किल ऑर्गेनिक फूड इत्यादि नाम दैट व्हिच इज नेचुरल एवमेव योगः अपि वेरी नेचुरल अस्ति शरीर आरोग्य प्राप्त्यर्थम् अतः जनानां तद्विषये महती अभिरुचिः आसक्तिः अपि अस्ति अतः एतद् उत्तम क्षेत्रं यथा मया उक्तं नॉन इन्वेसिव भवति योगः अनन्तरं
सर्वेपि एतस्य अभ्यासं कर्तुम् अर्हन्ति। हठयोग प्रदीपिका इति ग्रन्थः अस्ति, सः वदति युवा वृद्धः अतिवृद्धो वा व्याधितः दुर्बलोऽपि वा अभ्यासात् सिद्धिमाप्नोति सर्वयोगेषु अतन्द्रितः। कश्चित् युवकः भवतु, वृद्धः भवतु, अतिवृद्धः भवतु, व्याधियुक्तः भवतु, दुर्बलः वा भवतु, सर्वोऽपि योगस्य अभ्यासेन स्वास्थ्यं प्राप्तुं शक्नोति। अतः मार्केट दृष्ट्या वयं पश्यामः, योगः आबालवृद्धं सर्वेपि अभ्यस्तुं शक्नुवन्ति। अतः सर्वेषां कृते योगः अस्ति इति कारणेन अधिकजनानाम् अस्मिन् क्षेत्रे अवसरः भवति। यथा पूर्वमेव मया उक्तं, योगस्य फिजियोलॉजिकल बेनिफिट्स अपि बहु अस्ति, साइकोलॉजिकल बेनिफिट्स अपि अस्ति। शरीर हार्ट रेट, रेस्पिरेटरी रेट, cardiovascular efficiency, musculoskeletal flexibility, weight normalizes, sleep improves, immunity increases, pain decreases इति यत् अलोपति द्वारा सिद्ध्यति तत् सर्वमपि क्रमेण योगाभ्यासेन सर्वं सिद्ध्यति इति एतत् सर्वं रिसर्च फाइंडिंग अस्ति। मानसिक दृष्ट्यापि योगस्य अत्यंत महत्त्वम् अस्ति। नाम फिजियोलॉजिकल बेनिफिट्स अस्ति इति कारणेन स्पोर्ट्स मध्ये ये भवन्ति तेषां सर्वेषां कृते अपि योगशिक्षकाः अपेक्षिताः। नाम एतादृश हार्ट रेट, मस्कुलोस्केलेटल फ्लेक्सिबिलिटी, वेट नॉर्मलाइजेशन, स्लीप इत्यादि अत्यन्तं स्पोर्ट्स पर्सन्स कृते आवश्यकम्। अतः स्पोर्ट्स ट्रेनर रूपेणापि योग शिक्षकाणां तत्र अवसरः भवति। एवमेव मानसिक दृष्ट्यापि योगस्य बहु बेनिफिट्स अस्ति। Adjustment decreases anxiety, cognitive functions increases, इत्येवम् अनन्तरं self acceptance, self actualization, subjective well being, एतत् सर्वमपि psychological benefits। इदानीं वयं श्रुतवन्तः, सः वार्तामपि दृष्टवन्तः, सुशांत सिंह राजपूत इति मानसिक पीडा कारणेन एतत् लोकं परित्यज्य गतवान्। अतः मेंटल साइकोलॉजिकल काउंसलर रूपेण अपि योगशास्त्रज्ञः कार्यं कर्तुम् अर्हति। एवं फिजियोलॉजी वा भवतु, साइकोलॉजी वा भवतु, सर्वविध हेल्थ फील्ड मध्ये तत्र युवकानां कृते विशिष्य अवसरः अस्ति। नाम वेस्टर्न पैरेलल अस्ति एतस्य, परन्तु तेन समं भारतीयम् इदं योगशास्त्रं यदस्ति तदपि अत्यन्तम् एफेक्टिव् अस्ति। विदेशेषु इदानीं एमडी एंडरसन सेंटर टेक्सास इति एक राज्यमस्ति अमेरिका देशे, तत्र अहं गतवान्। तत्र इट इज द कैपिटल सिटी ऑफ हेल्थ इंडस्ट्री। अमेरिका देशे टेक्सास इति राज्यं, तत्र पेट्रोलियम अपि अधिकं मिलति, अन्यत् तत्र हेल्थ इंडस्ट्री नानाविध चिकित्सा क्रमाणां तत्र अत्यंतं विस्तृत अवसराः तत्र सन्ति। टेक्सास विशिष्य ह्यूस्टन इत्यादि प्रदेशेषु तत्र अत्यंतं श्रेष्ठमेकं केन्द्रम् एमडी एंडरसन सेंटर फॉर कैंसर इति अस्ति। तत्र योगा डिपार्टमेंट एव अस्ति। योगा डिपार्टमेंट किं नाम वदन्ति, माइंड बॉडी इंटरवेंशन सेंटर इति अस्ति। नाम शरीर मानसिक अप्रोच द्वारा रोग निवृत्त्यर्थम एक विभागः इति, तद् ऑन्कोलॉजी विभागे तदस्ति। तस्मात् सर्वत्र अवसराः भारते विदेशेषु सर्वत्रापि योगशास्त्रज्ञस्य अवसराः अवश्यमेव, योगाभ्यासिनः योगशिक्षकस्य अवसराः भवन्ति। सो हेल्थ प्रोफेशनल, सो आरम्भे कल्चरल एस्पेक्ट्स वयं दृष्टवन्तः। सो कल्चरल अम्बासिडर्स भवितुं शक्नुमः, हेल्थ प्रोफेशनल्स भवितुं शक्नुमः योगक्षेत्रस्य स्वीकारेण। तृतीयम् अत्यन्तं महत्वपूर्णं क्षेत्रमस्ति सोशियोलॉजिकल डायमेंशन इति। सामाजिक दृष्ट्यापि अहं समाजोपयोगी पूर्वतन कार्याण्यपि हेल्थ कल्चर तदपि समाजोपयोगी एव। विशिष्य साक्षात् समाजस्य नानाविधानि अंगानि यानि सन्ति तदुपयोगी कार्यमहं साक्षात् अहं कर्तुम् इच्छामि इति चेत् तदर्थम् अपि योगेन तदर्थमपि योगः एकम् उत्तमम् उपकरणं भवितुम् अर्हति। आदौ मया उक्तमस्ति, नाम यम नियमादीनां विषये मया उल्लिखितम्। अहिंसा, सत्यम्, अस्तेयं, ब्रह्मचर्यम्, अपरिग्रहः, शौचं,
सन्तोषः, तपः, स्वाध्यायः, ईश्वर प्रणिधानम् एते सर्वेपि उत्तम विषयाः। यथा एकं शौचम् इति एकं विषयं गृहीत्वा समाजे तस्य प्रचारः प्रवर्तते किल, तत्र स्वच्छता अभियान इति, तेन समाजे बहु परिवर्तनं। यदा स्वच्छतां वयं परिपालयामः तेन कारणेन रोगाणां न्यूनता इति कारणेन मम रोगार्थं यः धनव्ययः सः रक्षितः, अतः एकं कुटुम्बं रक्षितं भवति। अत्यन्तं सामान्य उद्योगं कश्चन करोति, सः शौचं पालयति इति चेत् किं भवति, तस्य परितः शौचं सर्वं सिद्धमस्ति इति चेत् तत्सर्वं शुद्धमस्ति इति चेत् किं भवति, तस्य रोगाः न भवन्ति। सः यावत् सम्पादयति तत् जीवनार्थं सः उपयोक्तुं, जीवने सुख शान्ति प्राप्त्यर्थं सः उपयोक्तुम् अर्हति, केवलं रोगनिवृत्त्यर्थं तत् व्ययः न गच्छति। तस्मात् यमनियमतः एकस्य विषयस्य शौचस्य प्रचारेण समाजे उत्तम परिवर्तनं तदागतमस्ति। एवं अहिंसा, सत्यम्, अस्तेयम् इत्यादि विषयाः अपि तत्र यमनियमेषु सन्ति। तत् मनसि निधाय तत् वयं समाजे अपि वयं प्रसारयितुं शक्नुमः। तेन क्रमेण आदर्श समाजस्य निर्माणं, यमनियम आधारित आदर्श, इदानीं करप्शन इति वदन्ति, ओ देशे महती समस्या करप्शन इत्यादि, परन्तु योगिनः के यमनियमपूर्णाः, अतः तत् एतादृश अंशानां प्रचारं वयम् अस्माकं सामाजिककार्येषु यदा यदा वयं तत् कुर्मः, अस्माकं योगाभ्यासेन समम् एतत् यदा नयामः, समाजे अपि परिवर्तनम् एतेन भवितुमर्हति। उदाहरण अन्यदपि एकं वदामि, नाम साक्षात् समाजकार्यम् एकम्, अन्यया दृष्ट्यापि समाजहितकार्यं योगेन भवति। एकं योगसूत्रमस्ति, अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः इति एकं सूत्रमस्ति। तद्विषये वदामि। नाम समाजहितं कथं कर्तुं शक्यते, एकं प्रचारः सर्वत्र सर्वेषां समीपं गत्वा नानाविध विचाराणां सद्विचाराणां प्रचारः, यथा वयं संस्कृतस्य प्रचारं वयं कुर्मः, संस्कृतेन सम्भाषणं, संस्कृतेन पठनं पाठनम् इत्यादि, एवं यमनियम विषये वयं यथा उक्तवन्तः तद्विषये अवेर्नेस् क्रियेटिंग्, तत् एकः उपायः समाजे परिवर्तन आनयनार्थम्। अन्योपि एकः उपायः अस्ति, तत् योगसूत्रे उक्तमस्ति, समाजे सत्परिणाम आनयनार्थं। किम् इति चेत् स्वात्म परिष्कारः, वयम् आत्मानं सम्यक् परिष्कुर्मः चेत् एतैः यमनियमैः एव प्रचारः अवश्यं करणीयः। अहं तेषां पालनं यदि सम्यक् करोमि, तेन समाजे स्वयं प्रभावः समीचीनः भवति इति। तत् सूत्रं किं वदति इति चेत्, अहिंसा प्रतिष्ठायां यदि कश्चित् अहिंसायां प्रतिष्ठितः भवति, by being firmly established in non-violence, किं भवति, तत् सन्निधौ वैरत्यागः, नाम तस्य समीपे ये भवन्ति ते अपि सेन्स् ऑफ एनिमिटी इत्येतत् परित्यजन्ति। तस्य कः अर्थः इति चेत्, वयं प्रायः अमरचित्रकथा इत्यादि पुस्तकानि वयं दृष्टवन्तः स्याम, तत्र चित्रं भवति, मुनिः ऋषिः इति चित्रं कथं लिखन्ति, एकः वृक्षः भवति वने, वनस्य वृक्षस्य अधः कश्चन ऋषिः उपविशति, सः ऋषिः मध्ये उपविशति, वामतः सिंहः, व्याघ्रः इत्यादि क्रूरप्राणिनः उपविशन्ति, दक्षिणतः डीर्, मृगः, शशः, राबिट् इत्यादि सर्वेपि सामान्य नाम अहिंसक प्राणिनः उपविशन्ति। ते सर्वे ऋषेः पुरतः शान्ततया उपविशन्ति इति। तस्य कः अर्थः, ऋषिः परिपूर्णतया अहिंसायां प्रतिष्ठितः जातः, तस्मात् तादृश मनुष्यस्य समीपं यदा परस्पर विरोधिनः, नाम सिंहः डीर् अथवा मृगः हरिणः, द्वयोः मध्ये स्वाभाविक वैरित्वम् अस्ति, तादृश स्वाभाविक वैरित्वमपि, वैरभावः, एनिमिटी अपि नश्यति। कस्य सन्निधौ, यः कश्चित् अहिंसायां पूर्णतया प्रतिष्ठितः, तस्य सन्निधौ ते सर्वे स्वस्य एनिमिटी परित्यजन्ति। अतः स्वात्म परिष्कारेण अपि समाजस्य परिवर्तनं कर्तुं तत्र योगशास्त्रे उपायाः सन्ति। वस्तुतः एतद् उपयुज्य
विदेशेषु एक्स्पेरिमेंट कृतवन्तः नाम अस्माकं कदाचित् अस्माकं शास्त्रविषये श्रद्धा न भवति परन्तु विदेशेषु एतस्य विषये प्रयत्नं कृतवन्तः तदपि भारतीय प्रेरणया एव ट्रान्सेंडेंटल मेडिटेशन इति जनाः सन्ति योगस्य जनाः ते वाशिंग्टन प्रदेशे क्राइम रेट बहु अधिकं जातं तस्मात् किं कृतवन्तः ट्रान्सेंडेंटल मेडिटेशन अभ्यासिनः शताधिकजनाः निश्चितवन्तः प्रतिदिनं वयं मिलित्वा उपविश्य संकल्पपूर्वकं ध्यानं कुर्मः किं संकल्पपूर्वक ध्यानं कुर्मः इति चेत् वाशिंग्टन नगरे क्राइम रेट न्यूनं भवतु इति संकल्पं कृत्वा प्रतिदिनं वयं ध्यानं कुर्मः इति एवं ते कानिचन दिनानि ते कानिचन दिनानि न कानिचन सप्ताहान् नाम कांश्चन सप्ताहान् ते एवं ध्याने यापितवन्तः सत्संकल्पेन क्राइम रेट न्यूनं भवतु इति तस्य प्रभावेण तेषां सर्वेषाम् अनुष्ठानस्य सम्भूय ध्यानस्य प्रभावेण तत्र क्राइम रेट न्यूनम् अभवत् इति एकं रिसर्च पेपर पब्लिश्ड अस्ति 1998 मध्ये जॉन हैक्लिन तस्य प्रिंसिपल किं वयं सर्वे अहिंसायां शान्त्यां प्रतिष्ठिताः चेत् दिस कैन बी रेडिएटेड सो पीस नॉन वायलेंस ट्रूथ इत्यादि यदस्ति तत्र वयं सर्वे एक गणशः वयं तत्र सम्यक् प्रतिष्ठिताः चेत् तस्य प्रभावः यथा पुष्पम् अस्ति चेत् तस्य सुगन्धः प्रसरति एवमेव सद्गुणेषु सम्यक् प्रतिष्ठिताः चेत् तस्य अदृष्टरूपेण अपि अनसीन वेज आल्सो योगेन प्रभावः भवति इति रिसर्च पेपर एव अत्र प्रकाशितमस्ति एवमपि समाजकार्ये ये रताः आसक्ताः एवमपि तस्य परिष्कार योगमुपयुज्य एवं वयं परिष्कारान् समाजे आनेतुं शक्नुमः स्वपरिष्कारेण समाजपरिष्कारः तत्रापि अवसरः अस्ति सोशियल वर्क अन्यदपि एकम् अहं कृष्णमाचार्य योगमन्दिरे कार्यं करोमि तत्रापि अन्य एकं प्रयत्नं कृतवन्तः योगाभ्यासिनः युवानः भवन्ति योगा प्रैक्टिसिंग यूथ एंड यूथ हू डू नॉट प्रैक्टिस योगा इति एवं टू ग्रुप्स सो तेषां लाइफ स्टाइल कथम् अस्ति अनन्तरं सोशियली रिस्की बिहेवियर कथम् अस्ति इति विषये एकं स्टडी कृतवन्तः 2003 अस्माकं विभागे रिसर्च विभागे तेन ज्ञातं चेन्नई नगरे एव कृतमस्ति तद् रिसर्च स्टडी 800 युवकानां समीपतः डेटा कलेक्ट कृत्वा एतत् स्टडी कृतवन्तः इट वाज फंडेड बाय ICSSR इंडियन काउंसिल फॉर सोशियल साइंसेस रिसर्च संस्थया केंद्र सर्वकारेण तस्य धनसाहाय्यमपि कृतं तस्य आउटकम किं जातं जानन्ति वा ये योगस्य अभ्यासं कुर्वन्ति युवकाः तेषां रिस्की बिहेवियर इति वयं दृष्टवन्तः किल स सुशांत सिंह सः आत्महननं कृतवान् इति तत् रिस्की बिहेवियर अनन्तरं रैश ड्रैविंग वेगेन यानचालनम् अनन्तरं अडिक्शन इन्टू तत् किं सब्स्टेंस अब्यूस् इति वदन्ति ड्रग अडिक्शन अल्कोहोलिज्म इत्यादि एतत् सर्वं सोशियली रिस्की बिहेवियर स्वस्य कृते अपि हानिः तादृशजनैः समाजे अपि हानिः भवति अतः ये योगाभ्यासं कुर्वन्ति तादृशाः युवानः तेषां मध्ये सोशियली रिस्की बिहेवियर इत्येतत् अत्यन्तं न्यूनं परन्तु तादृश विशिष्ट अभ्यासरहिताः तेषां पॉसिबिलिटी ऑफ सोशियली रिस्की बिहेवियर अधिकम् अस्ति इति अस्माकमेव रिसर्च स्टडी एकं निरूपयति अतः समाजे यदि परिवर्तनम् आनेतुम् इष्यते नाम युवकानां मध्ये यदि परिवर्तनम् आनेतुम् इष्यते एवं सोशियोलॉजिकल ट्रांसफॉर्मेशन यदि आनेतव्यं तत्र अपि योगस्य एकं महत् स्थानम् अस्ति तत्र ये आसक्ताः ते योगमेकम् उपकरणं कृत्वा यूनां मध्ये युवतीनां मध्ये प्रोफेशनल्स मध्ये समाजस्य नानाविध अंगानि सन्ति अनन्तरं समाजे अपि इकोनॉमिकली एंड सोशियली डिसएडवांटेजेस सेक्शन्स् सन्ति नाम धन दृष्ट्या अत्यन्तं क्लेशम् अनुभवन्ति तादृश जनाः भवन्ति तेषां किं भवति मानसिक पीडा भवति तेषां किञ्चित् योगाभ्यासेन मनसः शमनं कर्तुं शक्यते अन्यथा किं भवति इकोनॉमिकली डिसएडवांटेज इति कारणेन समाजविरोधी कार्ये अपि कदाचित् केचित् प्रवृत्ताः भवेयुः तेषामपि योगद्वारा सत्संस्कार प्रदानेन ते अपि
कर्मयोगादिषु रताः सन्तः समाजस्य कथं वयं कन्स्ट्रक्टिव्ली कांट्रिब्यूट कर्तुं शक्नुमः, न तु डिस्ट्रक्टिव्ली, तादृश भावनां वयं निवारयितुं शक्नुमः। अन्यत् मेनी तत्र अनाथगृहाणि भवन्ति, अनन्तरं फिजिकली डिसेबल्ड तादृश जनानां केन्द्राणि भवन्ति, तत्र सर्वत्रापि तदपि समाजस्य अत्यन्तं विशिष्टम् अङ्गं, तत्र सर्वत्रापि योगस्य महत् स्थानमस्ति। स्पेशल चैलेंज्ड चिल्ड्रन इति भवन्ति, नाम नानाविध साइकोलॉजिकल समस्या सहित बालाः नाम जनाः भवन्ति, तेषां कृते अपि योगद्वारा अत्यन्तं लाभः दृष्टः अस्ति, तदपि डॉक्युमेंटेड अस्ति। अतः सामाजिक कार्यं कर्तुं शक्नुमः, समाजे सत्परिवर्तनं आनेतुम् इच्छामः इति ये युवानः चिन्तयन्ति, यथा स्वामी विवेकानन्दः वदति, रिनन्सिएशन एंड सर्विस आर द आइडियल्स ऑफ द नेशन इति वदति। रिनन्सिएशन सर्विस इति विषये येषाम् आसक्तिः अस्ति, तेषां कृते योगेन अत्यन्त उत्तम डायमेंशन, योगः अत्यन्तं सबलम् उपकरणं भवति समाजे परिवर्तनम् आनेतुम् इति थर्ड डायमेंशन। चतुर्थ डायमेंशन द्वयमस्ति, अहं शीघ्रमेव समापयामि। एजुकेशनल डायमेंशन, अहं पठनं पाठनम् इत्यादि विषये इच्छामि इति चेत् अहं योग शिक्षकः, योग अध्यापकः, योग फिलासफी पाठयितुम् इच्छामि, योग आसनं पाठयितुम् इच्छामि, तत्र मम अभिरुचिः अस्ति। एस् अ टीचर ट्रेनर इति चेत् तत्रापि नानाविध संस्थाः सन्ति, कृष्णमाचार्य योगमन्दिरम् इत्यस्ति, अनन्तरं तत्र कैवल्यधाम इति महाराष्ट्रे अस्ति, प्रशान्ति कुटीरम् इति बेंगळूरु नगरे प्रसिद्धमस्ति, पतंजलि केन्द्रं बाबा रामदेव इत्यस्ति। एवं देशे ट्रेडिशनल योगा लर्निंग सेंटर्स अस्ति, तत्र सर्वत्रापि प्रशिक्षणं, BK अय्यंगार केन्द्रम् अस्ति, एवं नाना ट्रेडिशनल योगा सेंटर्स ऑफ लर्निंग अस्ति, तत्र ज्ञात्वा सर्टिफाइड प्रोफेशनल भवितुम् अर्हति। इदानीं योगा सर्टिफिकेशन बोर्ड इति एकं केन्द्र सर्वकारेण स्थापितमस्ति, अतः तत्र योगा इंस्ट्रक्टर 1, इंस्ट्रक्टर 2, अनन्तरं योगा आचार्य इत्यादि लेवल्स अस्ति, तत् सर्वं कृत्वा योग शिक्षकः अपि भवितुम् अर्हति। तदेव YCB इति मया उक्तम्, आयुष मिनिस्ट्री द्वारा योगा सर्टिफिकेशन बोर्ड अपि संस्थापितम्, अतः सर्टिफाइड योगा प्रैक्टिशनर भूत्वा तत्र योग पठन पाठनादि कार्यं वयं कर्तुं शक्नुमः। योगशास्त्रे नेट् अपि आगतमस्ति, नेट् नाम नेशनल एलिजिबिलिटी टेस्ट इति वदन्ति। अहं विश्वविद्यालय स्तरे कार्यं कर्तुम् इच्छामि, कॉलेज यूनिवर्सिटी लेवल मध्ये अहं पाठयितुं पठितुं तत् कार्यं कर्तुम् इच्छामि इति चेत् योगा नेट् कृत्वा योगा प्रोफेसर्स, असिस्टेंट प्रोफेसर, एसोसिएट प्रोफेसर, प्रोफेसर इत्यादि भवितुमर्हति। यतोहि नाना विश्वविद्यालयेषु इदानीं सेंट्रल यूनिवर्सिटीस् मध्ये योग विभागः सर्वत्र आनीयमानः अस्ति, अनन्तरं स्टेट यूनिवर्सिटीस् अपि अस्ति। अत्र विवेकानंद योगा यूनिवर्सिटी इत्यस्ति बेंगळूरु नगरे, अनन्तरं पतंजलि यूनिवर्सिटी अस्ति हरिद्वारे, लकुलीश यूनिवर्सिटी इत्यस्ति गुजराते, इत्येवम् अन्यत्र सर्वत्र अन्य विश्वविद्यालयेषु बेंगळूरु यूनिवर्सिटी, चेन्नई मद्रास यूनिवर्सिटी अस्ति, अनन्तरं तमिळुनाडु स्पोर्ट्स यूनिवर्सिटी इत्यस्ति, सर्वत्रापि योग विभागाः सन्ति, यत्र योगा प्रोफेसर रूपेण अपि कार्यं कर्तुं शक्यते। पुनः स्कूल कॉलेज इत्यादिषु करिकुलम मध्ये अपि योगस्य योजनं जायमानम् अस्ति, अतः प्रायः 2-3 वर्षेषु योगस्य विद्यालय अध्यापकानाम् अपि अत्यन्तम् आवश्यकता भवति। अनन्तरं योगा एजुकेशनल रिसर्च अपि कर्तुं शक्यते, विद्यमान कालस्य परिस्थितेः अनुसारं कथं नूतन शैल्या योगं वयं पाठयितुं शक्नुमः इत्यादि एजुकेशनल रिसर्च अपि तत्र साधयितुं शक्नुमः। विशिष्य संस्कृत दृष्ट्या संस्कृतेन योगः, योगेन संस्कृतम् इति संस्कृत संवर्धन प्रतिष्ठानेन अस्माकं संस्थया मिलित्वा कार्यं कृतं। 4 लेवल्स ऑफ टीचिंग मटीरियल अपि अस्माभिः निर्मितमस्ति। अतः संस्कृत योगयोः सम्बन्धः कथं, तत्र नूतन उपायाः के इति पठन पाठन प्रक्रियायामपि रिसर्च इत्यादि सर्वं एजुकेशनल डायमेंशन मध्ये येषां यूनाम् अभिरुचिः अस्ति ते अपि तत्र प्रवृत्तिं प्राप्तुं शक्नुवन्ति। अन्तिम रूपेण रिसर्च, अहं रिसर्च माइंडेड अस्मि, तत्र मम अवकाशः भवति वा योगशास्त्रे इति चेत् योगे अपि अत्यन्तम् उत्तम अवकाशाः सन्ति। योगे अपि द्विविध रिसर्च पॉसिबल अस्ति, अप्लाइड रिसर्च, लिटररी टेक्स्चुअल रिसर्च इति द्विविधम् अस्ति। अप्लाइड रिसर्च इति चेत् किं, फिजियोलॉजिकल एस्पेक्ट्स, नाम शरीरे नानाविध सिस्टम्स अस्ति,
डाइजेस्टिव सिस्टम इत्यस्ति, एक्स्क्रीटरी सिस्टम इत्यस्ति, अनन्तरं पल्मनरी सिस्टम इत्यस्ति, कार्डियाक सिस्टम इत्यस्ति। एवं एतेषु सर्वेषु अपि एतासु व्यवस्थासु योगस्य कथं प्रभावः इत्यादि, अनन्तरं नानाविध रोगाणां निवृत्त्यर्थं कथं योगः प्रभावी भवितुमर्हति इति रिसर्च स्टडी कर्तुं शक्यते। तत्र बेंगलूरु नगरे अन्वेषण इति एकं वेब लैब अस्ति, केंद्र सर्वकारेण स्थापित लैब अपि अस्ति। यत्र योग द्वारा जेनेटिक लेवल मध्ये कथं परिवर्तनम् आयाति इति स्टडी तावत् पर्यन्तम् अपि प्रवर्तमानम् अस्ति। सो योगास् इम्पैक्ट एट द जेनेटिक लेवल इत्यपि तत्र कार्यं कुर्वन्तः सन्ति। एवं एकः विभागः विशिष्य संस्कृतज्ञाः ये भवन्ति युवकाः, तेषां योगक्षेत्रे गवेषणे लिटररी टेक्स्चुअल रिसर्च इत्यपि अवकाशः भवति। अनेके प्राचीन योगग्रन्थाः सन्ति। इदानीं लभ्यमान योगग्रन्थाः केचन एव, परन्तु प्राचीनाः योगग्रन्थाः बहवः अप्रकाशिताः एव सन्ति। ये प्रकाशिताः तेषाम् अनुवादः, तेषां पाठनं, क्रिटिकल एडिशन इत्यादि तत्र वर्क तदपि बहु कार्यं तत्र अपि कर्तुं शक्यते। इत्येवं टेक्स्चुअल रिसर्च, अप्लाइड रिसर्च इत्येवं नानाविध हॉस्पिटल्स मध्येपि इदानीं यथा मया पूर्वम् उल्लिखितं एमडी एंडरसन सेंटर इति टेक्सास् मध्ये, तत्र इट इज अ मेन स्ट्रीम हॉस्पिटल एंड मेडिकल रिसर्च सेंटर, तत्र योगः प्रतिष्ठापितः। एवं नानाविध एम्स मध्ये अपि इदानीं योगस्य विभाग गवेषण विभागाः स्थाप्यमानाः सन्ति। तस्मात् तादृश रिसर्च मध्ये अभिरुचिः अस्ति इति चेत् तादृश युवकाः तत्र प्रवृत्तिं प्राप्तुं शक्नुवन्ति। तस्मात् किमस्ति, कल्चरल नाम पंच सकाराः इति दृष्टं किल, संस्कृतिः, शोधः, शिक्षणम्, अनन्तरम् अन्यौ द्वौ विषयौ कौ समाजः, अनन्तरं शिक्षा इत्येवं एतेषु पंचसु विषयेषु मम अभिरुचिः अस्ति। अतः अहं तत्र प्रवृत्तिं प्राप्तुं शक्नोमि। नाम अग्रे अहं योग प्रोफेशनल भवितुम् अर्हामि, योग रिसर्चर भवितुम् अर्हामि, योग एजुकेटर भवितुं शक्नोमि इति यूनाम् अस्माकं सिविलाइजेशनल फाउंडेशन्स् तः समाजे दातुं बहु अस्ति। अतः योगः तादृशम् एकं क्षेत्रं। परन्तु किम् अस्ति इति चेत् सर्वं श्रोतुं सम्यक् अस्ति, परन्तु अस्माभिः वी हैव टू प्रिपेयर अवर्सेल्व्स। नाम स्किल डेवलपमेंट इति इदानीम् अस्ति किल, अतः वी हैव टू होन अवर स्किल्स, वी हैव टू रिफाइन अवर स्किल्स। योगः नाम तत्र आसन प्राणायाम ध्यानादीनाम् अभ्यासः अस्माभिः करणीयः। यदि अन्येषां कृते पाठनीयं तर्हि अस्माभिः अभ्यासः स्वयं करणीयः। सामान्यतः इदानीन्तन स्कूल कॉलेज यूनिवर्सिटी एजुकेशन मध्ये कथम् अस्ति, मियर क्लासरूम लर्निंग अस्ति बेसिकली। प्रैक्टिकल्स इत्येतत् नॉट वेरी प्रैक्टिकल अस्ति, परन्तु योगे अभ्यासः स्वयं करणीयः यथा अन्येषां कृते पाठनात् पूर्वं। सो अतः इट इज एन एक्टिव फील्ड। अनन्तरं तत्र भाषाज्ञानम् आवश्यकम्, अनन्तरं मेथडालजीस् ऑफ रिसर्च तद्विषये ज्ञानं प्राप्तव्यम्। अन्य अलाइड डिसिप्लिन्स अस्ति, सैकालजी, आयुर्वेद, फिजियोलॉजी, अनाटमी इत्यादि, तेषामपि परिचयः प्राप्तव्यः। तत् श्रोतुं बहु कष्टमिव अस्ति, परन्तु एतत् सर्वं साक्षात् जीवनेन सह सम्बद्धमस्ति। अतः एतेषां सर्वेषां वयम् अभ्यासं कुर्मः चेत् आवर लाइफ विल आल्सो बी एनरिच्ड एंड वी कैन आल्सो बी टॉप प्रोफेशनल्स। योगशास्त्रे अन्येषां कृते सम्यक् योगदानं, समाजे उत्तम परिवर्तनं वयम् आनेतुं शक्नुमः। अतः योगेन अस्मिन् विश्वयोग दिने वयं उत्तमम् एकं संकल्पं वयं स्वीकुर्मः यत् मम जीवने योगः एकं नाम जीवने योगम् आनयामि, मम जीविका अपि, मम लैव्लीहुड अपि योगद्वारा भवितुमर्हति, मम जीवने अपि सद्विषयाणां योजनं योगद्वारा भवितुमर्हति इति एकम् उदाहरणम् उक्त्वा समापयामि। तत्र अगेहानंद भारती इति एकः न्यूयॉर्क मध्ये कश्चित् पाश्चात्यः एव तत्र न्यूयॉर्क प्रदेशे सः हिंदू धर्मेण आकृष्टः सन्यासी अभवत्। अनन्तरं तस्य नाम अगेहानंद भारती इति अभवत्। अनन्तरं सः अस्माकं समाजस्य विषये बहु स्टडी कृतवान्, बहु चिन्तनं कृतवान्। अनन्तरं तदाधारेण
भारतीयसमाजस्य विषये सः उक्तवान् तत्र पिज़्ज़ा एफेक्ट् एव भारतीयसमाजे कार्यं करोति। एतत् पिज़्ज़ा एफेक्ट् किम् इति चेत् तत्र पिज़्ज़ा ओरिजिनली इटली देशतः अस्ति, परन्तु तत् पिज़्ज़ा किम् अभवत्, कश्चित् अमेरिका देशीयः आगत्य इटली देशे पिज़्ज़ां खादितवान्। यथा अस्माकम् इड्ली दोसा भवति तथा इटली देशे पिज़्ज़ा अत्यन्तं विशिष्टं किमपि न। वयम् इड्ली दोसा इति चेत् तत्र कोऽपि विशेषः नास्ति किल अस्माकं, परन्तु अमेरिकातः कश्चित् आगत्य इटली मध्ये पिज़्ज़ा खादितवान्, अत्यन्तं सः इष्टवान्, तत्र अमेरिका देशं नीतवान्। अमेरिका देशे तस्य अत्यन्तं प्रचारः जातः, पुनः अमेरिकातः तत् इम्पोर्ट् अभवत् इटली मध्ये, तदा इटली मध्ये अपि पुनः तस्य प्रसिद्धिः जाता। एवं अस्माकं भारतदेशस्य शास्त्रमस्ति योगः, परन्तु अत्र विशेषेण तस्य विषये तादृशी आसक्तिः न आसीत् पूर्वम्। इदानीं किमर्थम् आसक्तिः, इदानीमपि बहु आसक्तिः, बहु परिवर्तनं, बहु प्रचारः जातः इति वक्तुं न शक्नुमः, परन्तु पूर्वापेक्षया सम्यक् अस्ति। अत्र महत् कारणं किम्, इतः आगत्य तत्र पाश्चात्यदेशे बहवः तत्र योगशास्त्रेण प्रभाविताः, अत्यन्तं सत्परिणामं ते प्राप्तवन्तः। तस्मात् किम् अभवत्, विदेशेषु प्रसिद्धम् अभवत्। विदेशे प्रसिद्धं जातम् इति कारणेन वयमपि तद्विषये इदानीं तत् चिन्तयितुम् आरब्धवन्तः। ओ ते अपि गृहीतवन्तः, तर्हि अस्माभिः अपि करणीयम् इति। परन्तु तादृशी दृष्टिः अस्माभिः परिवर्तनीया। अस्माकं देशे योगसदृश, योगः, आयुर्वेदः, सिद्धः इत्येवं नाना समीचीनविषयाः सन्ति। प्रथमम् अस्माभिः तद्विषये अभिमानः प्राप्तव्यः। तेन अभिमानेन अस्माकं प्राचीनशास्त्राणाम्, अस्माकं विज्ञानस्य विषये एव अस्माकं जीवनस्य समयं यदि यापयामः तर्हि अस्माभिः अस्माकं संस्कृत्यर्थम्, अस्माकं संस्कारार्थम्, अस्माकं सिविलैसेशन् इत्येतदस्ति, तस्य कृते उत्तमं योगदानं दत्तं भवति इति। वयं यदा जीवने at the end of the life वयं यदा पृष्ठतः दृष्ट्वा चिन्तयामः अस्माकं जीवने वयं किं विशिष्टं कार्यं कृतवन्तः इति, तदा यदि योगशास्त्रे एजुकेशन् वा रिसर्च् वा कल्चर् वा इत्येवम् एकं डैमेन्शन् स्वीकृत्य अस्माकं प्राचीनानां सद्विषयाणां प्रचारार्थम्, अनुभवार्थं कालं यापितवन्तः। तेन आत्मपरिष्कारं, आत्मनो मोक्षः, जगद्हितं च प्राप्तवन्तः इति चेत् मनसि एक अत्यन्तं मनसि एकः शान्तिः, सन्तोषः भवति। समाजाय अस्माकं संस्कृत्यर्थम् अस्माभिः योगदानं दत्तम् इति विषये अपि अत्यन्तं मनसि एकः सन्तोषः जायते। तदर्थं अनन्तरं तावदेव न, अस्माकं जीविकायाः अपि निर्वहणं सम्यक् एव भवति योगशास्त्रेण। अतः our livelihood will also be taken care of and our life will also be of a very great quality यदि वयं योगशास्त्रविषये अनया दृष्ट्या चिन्तयामः। एतावदुक्त्वा मम वचनानि समापयामि। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां प्राञ्जलिरानतोऽस्मि।